गतं मुकुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर। हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये। जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर। हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटं कुटसंयुक्तं स्थिरासनसमन्वितम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर हस्ताभिः सेवितं पार्श्वयोर्द्वयो बालसेनानि सङ्काशं करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये।